गिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं ज्वरादिमृत्युनाशनम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्भका नमामितं गणाधिपं कृपानमपयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागत्सङ्गवारणोर्जतं सरीसृपेशबन्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जताब्जबन्धुबालसन्ततिम् सुकादिमौ निवन्दितं गवाच्यमक्षरं प्रकामिष्टदायिनं सकामनं प्रपङ्क्तये चकासिनं चतुर्भुजैर्विकासिपद्मपूजितं प्रकाशदात्मतत्त्वकं नमाम्यहं गणाधिपम् स्वरादित्यदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृता सुरव्रजम् कराम्बुजैतरन्विकार शून्यमानश्रैर्हृद सदा विभावितं भजे श्रमापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्जितं क्षमानिधिं गणाधिपम् प्रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं न विभूतये सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं ज्वरादिमृच्छुनाशनम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्भका तौ गणाधिपं कृपानमपयोनिधिम् मुखाम्बुजप्रमोददानभास्करं करीन्द्रभक्त्रमानतागत्सङ्गवारणोजतम् सरीसृपेशबन्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जताब्जबन्धुबालसन्ततिम् सुकादिमौ निवन्दितं गकारवाच्यमक्षरं प्रकामिष्टदायिनं सकामनं प्रपङ्क्तये चकासिनं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशदात्मतत्त्वकं नमाम्यहं गणाधिपम् वरादित्यदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृता सुरव्रजम् कराम्बुजैतरन्विकार शून्यमानश्रैर्हृद सदा विभावितं मुदा भूमि भजे श्रमापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्जितं क्षमानिधिं गणाधिपम् रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं न विभूतये सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं ज्वरादिमृत्युनाशनम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्भका नमामितं गणाधिपं कृपानमपयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागत्सङ्गवारणोद्यतम् सरीसृपेशबन्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जताब्जबन्धुबालसन्ततिम् मौनि निवन्दितं गवाच्यमक्षरं प्रकामिष्टदायिनं सकामनं प्रपङ्क्तये चकासिनं चतुर्भुजैर्विकासिपद्मपूजितं प्रकाशदात्मतत्त्वकं नमाम्यहं गणाधिपम् स्वरादित्यदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृतासुरव्रजम् सुरव्रजम् कराम्बुजैतरन्विकार शून्यमानसैर्हृद सदा विभावितं मुदा भजे क्षमापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्जितं क्षमानिधिं गणाधिपम् क्षमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामितं मामितं विभूतये सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं ज्वरादिमृत्युनाशनम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्भका नमामितं गणाधिपं कृपानमपयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागत्सङ्गवारणोजतम् सरीसृपेशबन्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जताव्यबन्धुबालसन्ततिम् सुकादिमौ निवन्दितं गवाच्यमक्षरं प्रकामिष्टदायिनं सकामनं प्रपङ्क्तये चकासिनं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशदात्मतत्त्वकं नमाम्यहं गणाधिपम् रादित्यदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृता सुरव्रजम् कराम्बुजैतरन्विकार शून्यमानशैर्हृद सदा विभावितं मुदा भजे मापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्जितं क्षमानिधिं गणाधिपम् प्रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं न मामितं विभूतये रागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं नमस्कृतं गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्भका नमामितं गणाधिपं कृपानमपयोनिधिं गिरि जामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागत्सङ्गवारणोद्यतम् सरीसृपेशबन्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जताव्यबन्धुबालसन्ततिम् सुकादिमौ निवन्दितं गवाच्यमक्षरं प्रकामिष्टदायिनं सकामनं प्रपङ्क्तये चकासिनं चतुर्भुजैर्विकासिपद्मपूजितं प्रकाशदात्मतत्त्वकं नमाम्यहं गणाधिपम् रादित्यदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृता सुरव्रजम् कराम्बुजैतरन्विकार शून्यमानशैर्हृद सदा विभावितं मुदा भजे क्षमापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्जितं क्षमानिधिं गणाधिपम् क्रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं न विभूतये सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं ज्वरादिमृत्युनाशनम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्भका नमामितं गणाधिपं कृपानमपयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागत्सङ्गवारणोजतं सरीसृपेशबन्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जताब्जबन्धुबालसन्ततिम् सुकादिमौ निवन्दितं गवाच्यमक्षरं प्रकामिष्टदायिनं सकामनं प्रपङ्क्तये चकासिनं चतुर्भुजैर्विकासिपद्मपूजितं प्रकाशदात्मतत्त्वकं नमाम्यहं गणाधिपम् रादित्यदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृतासुरव्रजम् सुरव्रजम् कराम्बुजैतरन्विकारशून्यमानसैर्हृद सदा विभावितं मुदा भजे श्रमापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्जितं क्षमानिधिं गणाधिपम् प्रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं न विभूतये रागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं ज्वरादिमृच्छुनाशनम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्भका तौ गणाधिपं कृपानमपयोनिधिम् रीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागत्सङ्गवारणोद्यतम् सरीसृपेशबन्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जताव्यबन्धुबालसन्ततिम् सुकादिमौ निवन्दितं गवाच्यमक्षरं प्रकामिष्टदायिनं सकामनं प्रपङ्क्तये चकासिनं पद्मपूजितं प्रकाशदात्मतत्त्वकं नमाम्यहं गणाधिपम् रादित्यदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृता सुरव्रजम् कराम्बुजैतरन्विकार शून्यमानश्रैर्हृदा सदा विभावितं मुदा भजे क्रमापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्जितं क्षमानिधिं गणाधिपम् प्रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामितं विभूतये